द्वादशस्वरेभ्यः द्वादशगुणितं यन्त्रं विलिख्य तस्य मध्ये हृल्लेखा लेखनीया। हृल्लेखया अंकितं द्वादशभिः द्वादशाक्षरेभ्यः वासुदेवमन्त्रं वेष्टयेत्। कथं? ओम नमो भगवते अम ओम आम नम इम ओम इम भम उम गम ओम वम ओम एम ऐं तें ऐं वांग ओम ओम स्वम ओम देम ओम अम ओम वाम अम यम। तो ओम नमो भगवते वासुदेवाय इति मंत्रं नकार इति अकारेण अकारपूर्वकम् अकार आम नम अम ओम अम आम अम इति प्रथमाक्षर द्वादश स्वरेभ्यः एकैकं द्वादशाक्षरस्य एकैकं वर्णं वेष्टयेत्। यद्वा एकैकं तत्र शृङ्खला वर्तते, वेष्टनं नहि। जो अकारम अम ओम आम नम ओम आम इम मौम ईम भ भम एवं द्वादशाक्षर मंत्राणां पूर्वं द्वादशाक्षर स्वराः षण्ढवर्जा स्वराः सानुस्वारा लेखनीय। तदनन्तरं द्वादशकोणेषु अष्टकोणे अष्टाक्षरम्। बहिस्तस्य हृल्लेखायाः परितः द्वादशस्वराः द्वादश वासुदेव मंत्रस्य द्वादशाक्षराणि और षण्ढवर्ज मात्रका स्वरेभ्यः वेष्टितानि लिखेत। अस्य बहिः तेषु दलेषु यत् केसराः भवन्ति तेषां कोष्टकेषु खाते कर्णिकायां न कर्णिकायां नहि तस्य दलानाम् अंतराले धराणाम् अंतराले अष्टदलेषु वासुदेव नारायणाष्टाक्षर मंत्रं लिखेत। तदनन्तरम् अवशिष्टेषु चतुर्षु यदा ओम नकारः मकारः मोकारः नाकारः राकारः यकारः णाकारः यकारः तदनन्तरं शम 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 सम हम। तो एवं आहत्य द्वादशाक्षराणि भवन्ति। तदनन्तरं पुनः बहिरात् हृल्लेखया वेष्टनं कुर्यात् और ककारम् आरभ्य वकार पर्यन्तं लकारम् आरभ्य षकार पर्यन्तेभ्यः स्वरेभ्यः स्पर्श उष्माण और अंतस्थ और हलक्षेभ्यः तं यन्त्रं परिवेष्ट्य तदनन्तरं द्वादशगुणित यन्त्रस्य बहिः चन्द्रमण्डलम् अर्धचन्द्रम् लिखित्वा तस्य अभ्यन्तरे चतुरस्रं निर्माय और तस्य चतुर्षु कोणेषु री री लिरि लिरि नपुंसकानां लेखनं कुर्यात्। चिद्रूपा चिन्मया चिंता मणिश्री श्रोणि संज्ञका। तो एषु देवीनां तत्र चिद्रूपाया चिन्मया चिंतामणि इति वृश्चिक अस्य आवरण पूजायाम् एतासां पूजनं कुर्यात्। अर्थात् एतासां लेखनं विधाय ये चिद्रूपा इत्यादीनां द्वादशानां लेखनं विधाय आसामपि अर्चनां कुर्यात्। वृश्चिक यन्त्रस्य अर्चनया साधकः सन्तानं प्राप्नोति और धर्मेऽपि तस्य आस्था भवति। तो एवं मुक्तेन वृश्चिक राशि यन्त्रेण सन्तति प्राप्यते और तस्य धर्मे आस्था भवति। इदानीं धनुर्यन्त्रं पठ्यताम्। षट्कोणाबद्धबाणा विवरलसत् नारसिंहं तदन्तः षट्कोणाबद्धभासन विवरलसन्नारसिंहं तदन्तः शक्तेर्बाह्ये परा नुपररचित लघु संधर्णयुक् पंचकाद्यम अस्त्री सुबाद। जी स्वामी चरण। जी स्वामी चरणम। हम ध्वनि आया तो चलो। वृश्चिक राशि व्याख्याता धनुः यन्त्रे षट्कोणं विलिख्य तस्य बहिः आबद्ध बाणासनं दिवाकर महाभागानां पुरतः ग्रन्थः वर्तते। कथं दिवाकर शर्मा आगत जी स्वामी चरण।
षट्कोणाबद्धबाणासन विवरलसन्नारसिंहं तदन्ता शक्तेर्बाह्ये परानुप्ररचित साधु बाणासनं लघुसन्धिर्नियुक् पंचकाढ्यम्। बाणासनं भवति बाणस्य आसनं धनुः बाणासनं बाणासनं मत्यत्र ये किं भवति बहुव्रीहि वर्तते बाणासनं बाणैवासनं मस्य इति बाणनै किन्तु बाणस्य आसनं धनुः तत्र एकं रेखां दत्वा तस्योपरि यथा धनुराशिः लिख्यते यज्ञादौ तादृशं लिखित्वा तस्य परितः अष्टकोणं लिखेत् शक्तेर्बाह्ये परानु प्ररचित लघु संध्यरणयुक् पंचकाढ्यं बाणासनं तदनन्तरं षट्कोणं तदनन्तरं पंचकाढ्यं युगपंचकं पंचकद्वयाढ्यं किं पंचकद्वयं लघु संध्यरण ऐ उ रि लृ इति एकं पंचकम् ए ऐ उ औ अंग इति द्वितीयं पंचकम् इत्येतत् सन्धिपञ्चकम् वेष्टनक्रमं परानु प्ररचिता लृ ऐं ह्रीं ऐं ॐ ॐ ईं औं अम् अम् इति क्रमेण तस्य परितः तस्य षट्कोणस्य परितः वेष्टनं कुर्यात् अस्त्रीषु इतो षट्कोणेषु इति अर्थः आम् ईं ॐ ह्रीं लृं अह इत्येते शिष्टाः स्वराः उपरि लसत् शूल प्राप्तवर्गम् तो षट्कोणस्य अग्रभागः षट्कोणं विलिख्य षट्कोणानाम् अग्रभागे शूलसदृशं निर्मीयते यथा ये यन्त्राणि भवन्ति तत्र शूलं निर्मीयते षट्कोणं विलिख्य तस्य षट्कोणानाम् अग्रे एकैकस्य कोणस्य अग्रे त्रिशूलसदृशं निर्मीयते तद्भवति शूलं निरमाय प्राप्तवर्गः भूरेखाष्टास्त्रिकोण त्रिकोद्यद् उजहुलवकं चापयन्त्रं यदेतत् अस्य अग्रे उजल यदुजहुलवक अष्टकोणेषु यदुजहुलवक अस्य नाम भवति कामबीजम् कामबीजं विलिख्य तदनन्तरं होम बीजं लिख्येत् अस्य धनुः यन्त्रस्य हर्षा सुनन्दा दारुणा गगना घोरा रमा द्राविणी वीरा वीरिणी हारिणी सहरिणी मंदारिका द्वादश शक्तयः भवन्ति एतासामपि पूजनं कुर्यात् तो अस्य धनुर्यन्त्रस्य पूजनस्य किं फलं लक्ष्मी संततिः बुद्धिवश्यं बुद्धिः वश्यं पटुता कान्तिः और शुभा भक्तिः अस्य धनुर्यन्त्रस्य पूजनेन भवति। हाजी बॉबी जी मकर यंत्रम पठ्यते। जी स्वामी जी जी। मध्यस्थाया परितो विलसदनुपरात् स्वरप्राक्परार्धं सिंहार्णान्तस्थगण्डस्फुरतविहरिहरार्णं ग्रहणार्णवृतं च तद्बाह्ये षोडशार्णाक्षरवृतमुप कुद्योतितं कोणराजसोऽहं हंसाक्षराढ्यं मकर भवमिदं यन्त्रमिष्टार्थदायी। बॉबी भट्ट जी वर्तते। जी स्वामी चरणम ध्वनि न आयाति। निर्गत मध्यस्थाया परितौ आगत पुनः पठ्यताम्। जी स्वामी चरणम ध्वनि आयाति। मध्यस्थाया परितौ तो ध्वनि न आयाति। मध्यस्थाया परितो विलसदनुपरात् स्वरप्राक्परार्धं सिंहार्णान्तस्त्रगण्डस्फुरितहरिहरार्णं ग्रहार्णावृतं च तद्बाह्ये षोडशार्णक्षरवृतमुपकुद्योतीतं कोणराजसोऽहं हंसाक्षराढ्यं मकर भवमिदं यन्त्रमिष्टार्थदायी। कस्य आसीत् मकर यन्त्रम्। जी। मध्यस्थाया परितो अनुपरात् आप्तस्वर प्राक्परार्धम् इति अर्थात् पूर्वं
अम्मः आम् ईम् ईम् एवं एकम प्रथमम अन्त्यम द्वितीयम तृतीयम एवं औम् इति क्रमेण प्रथमः स्वरः अन्तिमः स्वरः द्वितीयः स्वरः चतुर्दशमः स्वरः एवं क्रमेण सिंहारणान्ताः एवं सम्पूर्णं वेष्टयेत् किं मध्यस्थां मध्यस्थायाः मध्यस्थ अच्छा मध्ये भवति क्षरोङ्कार क्षरोङ्कार विशिष्ट कोणत्रयं कोणत्रयस्य बहिः अकारम् आरभ्य और एवं क्रमेण अनुपरात्त स्वर प्राक् परार्धम् इति प्रथमः प्रथमः षोडशः द्वितीयः पञ्चदशमः तृतीयः चतुर्दशः एवं कृत्वा परितः वेष्टनं कुर्यात् गृहारणावृत्तिः हरिहरवाक्ये तो आदौ हरिहर इति हरिहर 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 इति लिखित्वा तस्य बाह्ये ग्रहाणां गृहाणाम् अक्षराणां वर्णानाम् अर्थात् ग्रहाणाम् अक्षराणां वर्णान् लिखेत् तत्र ग्रहाणां भवन्ति अकारस्वराः भवन्ति सूर्यस्य यरलवाः भवन्ति चन्द्रमसः ककारः भवति कवर्गः भवति कुजस्य चवर्गः भवति बुधस्य बुधः टवर्गः भवति गुरुः पवर्गः भवति शुक्रः टवर्गः भवति शुक्रः पवर्गः भवति शनैश्चरः और शासा भवति राहु ह लक्षा भवति केतु तो तस्य परितः एतान् स्वरवर्णान् ग्रहारणावृत्तिः हरिहरबाहो षोडशारणावृत्तिश्च तथैव कुर्यात् षोडशारणात् स्वदर्शने वक्ष्यमाणो ग्राह्यः अत्र षोडशारणः इति ओम नमो भगवते महासुदर्शनाय हुं फट् स्वाहा अस्यैव षोडशाक्षर इति नाम भवति अत्र षोडशाक्षराभ्यां व्रतम् इति शक्तिवेष्टनात् बाह्यमातृकावृत्तिरपि उक्ता स्वक्षेत्रवर्तिन इत्युक्तं गृहावरणं सर्वत्र समानम् इति केचित् सर्वथापि तत्र पृथक् गणनार्हम् यद्यपि ग्रहावरणं यथावत् वर्तते समानं वर्तते तथापि एतेषां पृथक् ग्रहणं गणना क्रियते केशवादि आवरण एव अन्तर्भूतत्वात् इति अवगन्तव्यम् तो पृथक् गणनायाः सति अपि केशवादि एतां केशवादि नामसु एव एतेषाम् अन्तर्भावः भवति इति अस्य मकरराशियन्त्रम् आवरणम् अस्य यन्त्रस्य शक्तयः का खलु मेधा हर्षा श्रद्धा कृपा रतिः वाक् सरस्वती प्रीतिः वाणी तृतीयावृत्तिरुक्ता मकरे विधानेऽस्मिन् तृतीयावृत्तिः वाणी इति च केशवादिभिः सहिता ग्रहा क्रमात् स्वक्षेत्रवर्तिनः स्युः एतद्विधानम् अर्चयित्रीणाम् अनेन मकरराशियन्त्रस्य विधानेन धनधान्यादि समृद्धिर्भवति इदानीं कुम्भराशियन्त्रं पठ्यताम् शक्तिश्री कामबीजै फुटित हरिहर ब्रह्मभिश्चावृत्तान्तर्बीजं कोणद्विषटकस्फुरत् नृहरिबीज प्रतिद्योतितञ्च आदिक्षान्तैश्च वर्णैर्व्रतमवनि गृहद्बन्धकोणान्तकाम श्रीशक्तिश्चमारणचिन्ता मणिमनुतदिदं श्रीकरं कुम्भयन्त्रम् कुम्भयन्त्रे सर्वादौ श्री शक्ति श्री तदनन्तरं ह्रीं हरिः श्रीं हरः और क्लीं ब्रह्म एवं क्रमेण आवृत्तिः आदिक्षान्तैः हरि तत्र शक्तिबाह्ये अवनिग्रह शक्ति श्रीकामबीजै पुटित हरिहर ब्रह्म ब्रह्मवीः आवृत्तान्तबीजं कोणद्विषटक द्वादश स्फुरित नृशरिबीज प्रतिद्योतितं नृशरिबीजं श्रों बीजं प्रतिद्योतितम् आदिक्षान्तवर्णैः वृत्तम् अवनिग्रह चतुष्कोणं गृहद्वन्द्वकोणान्तकाम श्रीशक्ति क्षमारण चिंता श्रीबीजं शक्तिबीजं क्षमा प्रतिधरणी बीजं चिंतामणिम् इदं च तत्श्रीकरं कुम्भयन्त्रम् अर्थात कुंभराशेः मूलाधारे द्वादशगुणितयन्त्रं वर्तते प्रथम द्वादशगुणिते यन्त्रे द्वादशगुणितयन्त्रं निर्माय तस्य कर्णिकायां शक्तिबीजं ह्रीं लिखेत्
तदनंतरम श्रीं ह्रीं ह्रीं श्रीं क्लीं, तदनंतरम हरिहर और ब्रह्मा, ह्रीं हरि श्रीं हर क्लीं ब्रह्मा इति क्रमेण एनं श्रीं श्रीं ह्रीं ह्रीं हरि श्रीं हरः क्लीं ब्रह्मा, ह्रीं हरि श्रीं हरः क्लीं ब्रह्मा इति क्रमेण परितः वेष्टनं कुर्यात्। केवल कतिवारं लिख्यते? चतुर्वारं। चतुर्वारं लिखित चतुर्वारं लेखनेन तत्र आहत्य द्वादश कोणाः भवन्ति। तदनन्तरं द्वादशकोणेषु क्षरं बीजं लिखित्वा अकारादिक्षकारेभ्यः सम्पूर्णं यन्त्रं वेष्टयेत्। तत्पश्चात् यन्त्रं यन्त्रात् बहिः चतुरस्रयुगमं निर्माय अष्टकोणेषु प्रागादिदिक्षु कामः, श्री, रतिः, शक्ति, धरा दिक्षु उपदिक्षु चिन्तामणि बीजं हृल्लेखां लिखेत्। एवं भवति कुम्भयन्त्रं। कुम्भयन्त्रेण किं भवति? लक्ष्मी प्राप्तिः भवति। अग्रे पठ्यताम्। अच्युत कामिनी भानुमनुज्ञा विश्वतनुर्विमला हरिभद्रे सूक्ष्म सरस्वती नंदन संध्या स्यादिति मध्य कथा वृतिरेषा अवनि पशुपुत्र संपदमपि पितृसौख्यं च हृत्प्रबोधं च कुरुते विधानमेतत् प्रयुक्तेरन्ते च निर्वृत्तं परमाम्। अच्युत कामिनी भानुमनुज्ञा। अच्युतः कामिनी, भानुः मनुज्ञा, विश्वतनुः विमला, हरिः भद्रा, सूक्ष्म सरस्वती, नंदन संध्या। एतेषां एक द्वि त्रि चतुः पंच षट् षट्कोणेषु षट् युग्मानां वर्जना क्रियते। पद्मपादाचार्य विवरणकार मते विवरणे कुंभराशि पूजा विधाने अंग वासुदेवादि अच्युत अनंत केशव मत्स्य केतु इंद्र इत्यादीन आहत्य नवावरण पूजनं भवति। अनेन विधिना यदि कुंभ यंत्रस्य अर्चना क्रियते तो साधकः धन, धरा, पुष्प, पशु इत्यादि संपदां प्राप्नोति, पितृसुखम् अपि प्राप्नोति और सर्वान्ते स्वान्तः चेतना अर्थात निर्वृत्तिं, परमां निर्वृत्तिं, मोक्षं च प्राप्नोति। अर्थात मकर यंत्रस्य, कुंभ यंत्रस्य उपासकः अर्चकः भुक्तिं मुक्तिं च प्राप्नोति। व्यन्वेष्यद्रह्स्व दीर्घा समभिवृतमः बीजमस्रेषु षट्सु। पठ्यताम्। द्योतत्सौरमारलक्ष्मी गिरिदुहृति धरा बीजकम्प्रों स्मेतं बीतं काद्यैकशान्तैर्बहिरपि च कोको नाष्टकोल्लालसिंहसं सर्वार्थान् साधकेभ्यो वितरति विधिवत् कल्पितं मीनयन्त्रम्। यदि विधिवत् मीन यंत्रम कल्प्यते, लिख्यते, तर्हि साधकस्य सर्वान् साधकेभ्यः सर्वार्थान् धर्मार्थ काम मोक्षान् विदधति। कथं लिखेत्? मीन राशि द्विस्वभावकः अथ मीन यंत्र षड्गुणितम्। षड्गुणिते मध्ये महाबीजं, तस्य परितः ये महाबीजं मन्ये हृल्लेखा एवत्र भवति। ह्रस्वद्यौत अन्य ह्रस्व दीर्घा समृत महाबीजम। महाबीजम विन्यसे व्यन्येष्यत् ह्रस्व इति अमाम ओम ईम ईम ओम ह्रीं ह्रीं लिरीं लिरीं ओम ऐं ईं ओम अमः इति क्रमेण पूर्ववत् यथा लिखितं तथैवावृत्तिः कार्या विधिवत् कल्पितं यंत्र हलादि यंत्र हृदादिकं सूचयति। हृदं तस्य यंत्रे यत् गह्वरं कोण इत्यादिकं निर्मीयते यंत्रलेखन समये तत् एवं विधं यंत्रं भवति। तत्र षड्गुणित यंत्रस्य मध्ये महाबीजम्, अस्य परितः स्वराः, अस्य परितः यंत्रस्य षड्कोणेषु सौः क्लीं श्रीं ह्रीं ग्लौं प्रौं इति षड्कोणेषु षड् बीजाक्षराणि लिखेत्। तदनन्तरं ककारम् आरभ्य वकार पर्यन्तान् वलयः
कं खं गं घं घं झं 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 इति वलयं निर्माय द्विवारं तस्य कादि कादिशान्त वर्णानां लेखनं कुर्यात्। तदनन्तरम् अष्टकोणेषु हंसं हंसः इति लिखेत्। तदनन्तरं कुकोणाष्टकोल्लासी हंसः, कोणेषु हंसः और दिक्षु और कोणेषु हंसं लिखित्वा एवं विधं मीनयन्त्रं निर्माय अस्य अर्चनया साधकानाम् अभीष्टं फलति। हृष्टिर अस्य मन्त्रस्य शक्तया का हृष्टिर्व्युष्टिस्तुष्टिरिष्टा सपुष्टिकान्तिर्मेधा मंगला वामसंज्ञा दुर्गा प्रज्ञा भारती मध्य संस्था वाक् सामर्थ्यम श्रीकरम स्यात् विधानम। तो भारती इत्यादि 12 दृष्टि व्युष्टि तुष्टि इत्यादि शक्तीनां पूजनं क्रियते। 12 शक्तीनां पूजनं क्रियते। 12 शक्तीनां पूजनेन वाक्पटुत्वम् अर्थात वाग्मी भवति। अस्य अर्चकः संपत्तिं प्राप्नोति और संपत्ति प्रदानं करोति। अयं यन्त्रः पूजितः। वासुदेव तत्र आवरण पूजायाः क्रमे वासुदेव ऋषिकेश केशव ध्वज इंद्र इत्यादीनां सप्तावरणम्। येषां सर्व बहिरात् यदा पुरा प्रोक्तं भूपुरं द्विवलयान्वितं भवति। यत्र तृतीये केतु इत्यादि इंद्र अग्नि यम निरति वरुण वायु इत्यादीनां पूजनं भवति। अस्य ये पुण्यभाजाये विविधाने धरणीव्रतादि दीक्षा विधीन विधिना प्रकुर्युः। धरणीव्रतम धरणीय ये पृथ्व्या ये पृथ्वी इत्यादि धरणीव्रतं कश्चित् व्रतं भवति। पृथिव्याम् उपविश्य यद्वा धरणीव्रतं पयःसक्तु स्थण्डिले शय भूमौ शयनादि व्रतं ये अनुपालयन्ति तेभ्यः ते पुण्यभाजो नितरां समृद्ध्या सपुत्रदारा सुखिनो भवन्ति। मीनयन्त्रस्य एतत् फलं वर्तते। अन्यत् फलं दीर्घायुषो मुख्यतरेन्द्रियाश्च महाप्रभावास्तमसमानवीर्या कलेवरान्ते विगताधयस्ते विष्णोरनन्यं पदमाप्नुयुः। काले कालात्यये कलेवरान्ते कलेवरान्ते कलेवरस्य यदानीम् अन्तः मृत्योरनन्तरं ते विष्णोः परमं पदं प्राप्नुवन्ति इति 12 राशीनां यन्त्राणां तेषां शक्तीनां और तेषाम् अर्जनेन किं फलं भवति इति एतावता मीमांसितम्। येभिर्विधेया कलशाश्च तत्तत् मासोक्तयन्त्रेषु नरैर्यथावत्। राशिशक्तीनां पूजनावसरे यथात्र यन्त्राणां निरूपणं कृतं तथैव निरमाय तेषां मध्ये एकैकः कुम्भः कलशः स्थापनीयः। तो तस्मिन् दीक्षादि समये तस्य मध्ये किमपि कलशेषु विनिक्षिपेत्। कलशेषु विनिक्षिपेत् हाटकपट्टे सुवर्णपट्टे यन्त्रं निर्माय स्वर्णफलके 12 राशीनां यन्त्राणि निर्माय और 12 घटान् संस्थाप्य तेषु घटेषु तत्र मेघादीनां यन्त्रान् निर्माय तेषु निक्षिपेत्। तदनन्तरं तेन यन्त्रकलशं गुरवे प्रददातु संयतमति सुमति। तदनन्तरं तेभ्यः गुरुणा तेभ्यः शिष्यः अभिषिच्यते। गुरुश्च तस्मिन् लिखितं यत् यन्त्रं स्वर्णमयं यन्त्रं भवति तद्गुरवे दीयते। सम्पूर्णं कुम्भ एव तत्र घट एव गुरवे दीयते। दुरितापनोदविद द्युतै यशसे श्रेय सम्पदि संयतये। अनेन किं भवति? गुरोः यन्त्रकलशं च अभिषिच्य गुरुश्च यन्त्रकलशेभ्यः शिष्यम् अभिषिञ्चेत् और गुरुः शिष्यः तान् कलशान् तस्मिन् निक्षिप्तान् हाटकपट्टान् यस्मिन् यन्त्रादीनि लिखितानि सन्ति तान् सर्वान् गुरवे दद्यात्। अनेन दुरितानां पाप्मनाम् अपनोदनं भवति। दुरितापनोदविधये द्युतये यशस्ये। अनेन दुरिताः पाप्मा नश्यन्ति और द्युतिमान् भवति, यशस्वी भवति, श्री प्राप्यते, मति संयते अर्थात लक्ष्मी मतिः तस्य
एकाग्रचित्तवृत्ताकः स शिष्यः भवति। तस्य येषां यागविधीनाम् एकेन तु पूजयंस्तदवसाने तत्तन्मूर्तिप्रीत्यै संस्तोतव्यो अनया हरिस्तुत्या। एवं एकैकस्य एकैकस्य एकैकायाः राश्याः यन्त्रं निर्माय तेन भगवतः अर्चनां विधाय द्वादश यन्त्रेषु 12 घटेषु भगवतः अर्चनादिकं विधाय तदनन्तरं अनेन विष्णुस्तोत्रेण स्तवनं कुर्यात्। तो स्तोत्रं कीदृशं पठ्यताम्। प्रसीद जी। भगवन्मह्यं ज्ञानकुण्ठितात्मने तवाङ्घ्रिपङ्कजरजोरागिणीं भक्तिमुत्तमाम् अज प्रसीद भगवन्नमितद्युतिपञ्जरा अप्रमेय प्रसीदास्मदुःखान् तस्य अर्थः पुरुषोत्तमा। स्पष्टं भवति। हे भगवान्, हे श्रीहरिः, मह्यं ममोपरि अज्ञानात् कुण्ठितात्मने अज्ञानेन मम अहं स्वस्मिन् कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व इत्यादीन् आरोप्य अतीव कुण्ठितोऽस्मि। कथम्? अज्ञानेन। प्रसीद भगवन् मह्यम् अज्ञानात् कुण्ठितात्मने तवाङ्घ्रि पज पंकज रजो रागिणीं भक्तिमुत्तमाम्। तो भक्तिमुत्तमाम् अग्रेणन्वयः अज प्रसीद उत्तमां देहि इति वाक्यशेषः। प्रसीद भगवन् मह्यम् अज्ञानात् कुण्ठितात्मने तवाङ्घ्रे पङ्कजरजोरागिणीम् उत्तमां भक्तिं प्रयच्छ इत्यस्य पदसङ्गतिः भविष्यति। अज प्रसीद भगवन्नमितद्युतिपञ्जर प्रमेय प्रसीदास्मत् दुःखहन् पुरुषोत्तमा। हे दुःखानां व्याघातकः पुरुषोत्तमः, हे अजः जन्मादिरहितः, हे भगवन्। भग अर्थात षण्णां भग इति ऋणा भवति ऐश्वर्यस्य समग्रस्य वैराग्य यशस्श्रियः येषां निदान अमितद्युतिपञ्जरः। ये अमितद्युतिः यस्य परितः यदा सूर्यस्व प्रभा प्रवेकेण सूर्यः आच्छन्नः भवति तथैव भगवान् श्री हरिः विष्णुः स्व अमितद्युति पंजराभ्यन्तरे निगूढः भवति। तो एवं विधः अप्रमेयः प्रमात्रकूटौ यस्य कदानीमपि प्रमेयकूटौ यस्य अवतारः न भवति, हे तादृश भगवन्, हे दुःखस्य हर्ता पुरुषोत्तम प्रसीद। अस्मद्दुःखम् अस्मदादीनां दुःखादीनां हर्ता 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 पुरुषोत्तम अस्माकम् अस्माकम् उपरि तत्र प्रसन्नो भव। प्रसीद। स्वसंवेद्यरूपत्वात् रूपात् आनन्दात् मन्ननामय अचिन्त्यसार विश्वात्मन् प्रसीदेश निरञ्जन। स्वसंवेद्य रूप स्वसंवेद्यः यस्य प्रकाशनाय अन्यत् कश्चित् प्रकाशान्तरम् नापेक्षते ततः प्रमाणभूतः प्रमाणस्य विप्रमाणभूतः तस्य सिद्ध्यर्थं कश्चित् प्रमाणादि आडम्बरः न अपेक्षते। यत्र लक्ष्यः अलक्ष्यत्वात् लक्षणप्रमाणाभ्यां भवति वस्तुसिद्धिः तत्र प्रमाणस्य विप्रमाणभूतत्वात् तस्य वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत भेदविदेव चाहम् इति रीत्या स्वसंवेद्य। तर्हि स्वसंवेद्यत्व स्वस्मिन्नेव स्वात्मानं जानाति स भवति स्वसंवेद्यः। ये तादृश आत्मन् आनन्दात्मन् अनामय अनामय संसार रोगादि रहितः हे आनन्दात्मन् निर्दिशय आनंद रूप अचिन्त्य सार यस्य सारः अचिन्त्य चित् अर्थात चिंता चिंतन चित्तादि अंतःकरण असंभिन्नत्वात् अचिन्त्य। हे विश्वात्मन् प्रसीद। हे निरंजन अंजनम अंजन भवति ये आच्छादकम् आवारकत्वं तद्रहितं तन्न विद्यते यस्य इति निरंजन। हे निरंजन हे ईश प्रसीद। प्रसीद तुंगतुंगानां प्रसीद शिवशोभन प्रसीद स्पष्ट गंभीर गंभीराणां महादिते। हे तुंगतुंगानां तुंगतुंगानां शिखराणां शिवः
तुंगानां ये तुंगानां पर्वतानां पर्वतशिखराणां प्रसीद तुंगानां उच्चानाम् उच्चेषु पर्वतसौधशिखरेभ्यः अपि उच्चतरः हे शिव हे शोभन प्रसीद स्पष्ट गंभीर गंभीराणां महादिते हे स्पष्ट अच्छा स्पष्टे अच्छा गिरीश अच्छा वदामसि इत्यादिभिः तत्र प्रोक्तं गीत रुद्र्यां हे गंभीराणां महादिते हे गंभीरः स्पष्टः प्रसन्नः स्पष्टः गंभीरः और गंभीरेषु अपि यः महाद्युतिमान् यः हे शिव ममोपरि प्रसीद प्रसीदार्द्रार्द्रजातीनाम् आर्द्राणाम् आर्द्रजातीनाम् उपरि प्रसीद प्रसीद अन्तान्तयायिनाम् ये अन्ते अंतम अर्थात ये आर्द्रार्द्र जातीनाम ये आर्द्र आर्द्र जातीनाम आर्द्रम आर्द्र आर्द्र जातीनाम अंतयायिनाम अंतः आर्द्र जातीनाम अंतयायिनाम अंतकस्य भी अंतकः और आर्द्राणाम अपि आर्द्रः तत् करुणया आर्द्र आर्द्र इति कारुण्य विपेक्षया भवति आर्द्र आर्द्राणां परमकारुणिकानाम् अपि परमकारुणिकाः ये और जाति अंतान्तयायिनाम् अंतयायिनः ये केचन मर्त्यधर्माणः तेषामपि अन्तकाः ममोपरि प्रसन्नः भव गुरोर्गरीया सर्वेषां प्रसीदानन्तदेहिनां पठ्यतां पंडित जी। जी जी स्वामी जी। गुरोर्गरीय सर्वेशा प्रसीदानंत देहिनाम जय माधव मायात्मन जय शाश्वत शंखवित जय सुंदर सौम्यात्मन जय केशव केशिहन जय शारंगधर श्रीमन जय नंदक नंदना जय चक्र गदा पाणे जया जय जनार्दना जय रत्नो कराबद्धा करीटाक्रांत मस्तका जय पक्षपति छाया निरुद्धार कराकरा नमस्ते नरकाराते नमस्ते मधुसूदना पक्षिपति गरुड़ नमस्ते पक्षिपति गरुड़ जी जय पक्षिपति छाया पक्षिपति छाया निरुद्धार अनिरुद्ध अर्क कराकर आकरः अनिरुद्ध अर्कः ये सूर्य सदृशः यस्य करे भवति किं नाम चक्रम नमस्ते नरकाराते नरकासुरस्य अरातिः नरकाराति नमस्ते मधुसूदन नमस्ते नलिनापांग नमस्ते नयनांजना नमः पापहरेशाना नमः सर्वभयापः नमः संहृत सर्वात्मन नमः संभृत कौस्तुभः नमस्ते नयनातीता नमो अतिक्रांत वाक्पथ नमो विभिन्न गेयांशा नमः स्मृतिपथातिका नमः त्रिमूर्ति भेदेन सर्गस्थित्यंत हेतवे विष्णवे त्रिदशाराति जिष्णवे परमात्मने चक्रभिन्नारिचक्राय चक्रुणे चक्रबंधवे विश्वाय विश्ववंदाय विश्वभूतात्मने नमः नमोस्तु योगी ध्येयाय नमोस्त्वध्यात्मरूपिणे भक्तिप्रदाय भक्तानां नमस्ते मुक्तिदायिने मनोवाक्य भुक्तिप्रदाय भक्तानां नमस्ते मुक्तिदायिने भक्तानां कृते भुक्तिं भोगम अपि प्रयच्छति स्वर्ग वैकुंठादि लोकेषु और मुक्तिदायिने सद्यः मुक्ति स्वात्मा भेदेन अभ्युपगमकत्वात् मोक्षम अपि प्रयच्छति मनोवाक् काय चेष्टा स्युः ध्यान स्तुति नमस्क्रिया देवेश कर्म हे सर्वं हे भक्तिदायिने हे मुक्तिदायिने मम मनसा वचोभिः शरीरेण यत्किमपि मया चेष्ट्यते तत्सर्वं भवतां ध्यान स्तुति नमस्क्रिया स्यात् अर्थात मया यम यम यद्यत् क्रियते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा नुसृतस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। तत्र स्वस्मिन् यत्किमपि मनोवाक् चेष्टापि यत्किमपि क्रियते तत्सर्वं भगवदाराधनं भवति। देवेश कर्म सर्वं मे भवेदाराधनं तव विषयेष्वपि संगो मयि हुतं विष्णु तवाच्युते।
विषयेष्वपि संगो मे हुतं विष्णु तव विषयेषु यद् विषयेन्द्रिय सन्निकर्ष जन्य यत्किमपि प्रतीतिः भवति तदपि तत् विषयान् भुञ्जानः अपि मया भगवतः होमैव तावत् स्यात्। इंद्रियाणीन्द्रियार्थे तु अंतर्निरिंदन समिंदन मेधमाने मोहांधकार परिपंथिनि संविदाग्नौ कस्मिंश्चित् अद्भुत मरीचि विकास भूमौ विश्वम जुहोमि वसुधादिशिवावसान्। सुषुम्ना वर्तमना नित्यम अक्षवृत्तिं जुहोम्यहम्। तो यत्किमपि विषयेषु यन्मो संगः भवति तच्च भवतां होमतुल्यं स्यात्। इति हवन जपार्चा भेदतो विष्णुपूजा निरत हृदय करमा यस्तु मंत्री चिराय सकल सकल कामान् प्राप्य हृष्टान्तरात्मा जनन मृत्यु वियुक्ता उत्तम मुक्तिमेति। हवन जप अर्चना इत्यादीनाम् एतावता ये केचन भेदाः भिन्न भिन्न प्रकाराः अत्र प्रतिपादिता भगवता अस्मिन् ग्रन्थे। विष्णु पूजा निरत हृदय कर्म विष्णो पूजा पूजायां यः सदैव निरतः चित्तेन हृदयेन यः तत् विष्णोर् पूजासु निरतः समन्त्री चिराय सकल सकल कामान् प्राप्य तेन तस्य सर्वापि कामना पूर्यन्ते मनसि प्रसादः भवति हृष्टान्तरात्मा जनन मृत्यु वियुक्ता तस्य जन्म मृत्यु परंपरायाः विच्छेदः भवति और उत्तमा मुक्तिम् अर्थात् सर्वोत्तमा मुक्तिर्भवति सद्यः मुक्ति तां परंपरया विवेक वैराग्य परिपाक पुरस्सरं महावाक्यार्थम् अवाप्य ब्रह्मात्मैक्य ज्ञानं प्राप्य स तु मोक्षम् अपि प्राप्नोति। अथोच्यते द्वादश वर्ण संज्ञो मंत्र सुसांगः सजपस्स होम विधानतोऽयं प्रतिजप्य भक्त्या भुक्तेश मुक्तेश पदं भवे। इदानीं द्वादशाक्षर मंत्रस्य द्वाविंशे पटले अस्य निरूपणं भवति। द्वादशाक्षर मंत्रस्य अस्मिन् नित्याषोडशी कारणवे भगवती पृच्छति परमेश्वरं भगवतः सर्वेपि यन्त्राः तन्त्राः सर्वविधाः पंचस्रोताः किम् एकादश वा दश वा पंचस्रोताः यत्किमपि तन्त्रं वर्तते तत्सर्वं भवता अस्माकं कृते मम कृते तत् ज्ञातं किन्तु नित्याषोडशी कारणवः न ज्ञातम्। नित्याषोडशी कारणवः यद्भवता न ज्ञातं तस्य किं रहस्यम्? ईश्वर उवाच ईश्वरः कथयति शृणुदेवी प्रवक्ष्यामि नित्याषोडशी कारणवं न कदाचित् मया ख्यातं सर्वतन्त्रेषु गोपितम्। इदानीमेव तव यदा त्वया पृष्ठेन मया न ज्ञापितम् इति न कदानीमपि न ज्ञातं। मम हृद्व्योम्न्यवस्थितं कदाचित् मया नैव आख्यातं सर्वतन्त्रेषु गोपितम्। अत एव बहु तन्त्रेषु गोपितं वर्तते। कालभेद कल्पनया भूतत्वेन व्यवहारः वेद्यत्वेन च प्रत्यक्षत्वाभावात् पारोक्षेण अशेष विभूत्याश्रयत्वात् ईश्वरः। पंचमे श्लोकैः नित्यानां नामधेयानि कथयति शृणुदेवी। ये शृणुदेवी इत्यादि आरभ्य तत्र पंचश्लोकेभ्यः नित्यानां नामधेयानि कथयति। शृणु स्फुटम् अवधारय प्रवक्ष्यामि प्रकर्षेण वाक्यप्रबन्ध तत्रादौ पर्यन्तां विमर्शपदवीं नेष्यामि नित्या षोडशी कार्णवम् इति। तत्र नित्यानां षोडशिकानां नित्यानाम् अर्णवः समुद्रः। तत्रादौ प्रथमा नित्या महात्रिपुरसुन्दरी पठ्यतां भवेत्। ततः कामेश्वरी जी जी नित्या स्वामी। नित्या च नित्या च भगमालिनी भगमालिनी नित्यकलिन्ना विदा नित्या भैरुंडावन निवासिनी महाविद्येश्वरी दूती त्वरिता कुलसुंदरी नित्या नीलपताका च विजया सर्वमंगला ज्वाला मालिनी चित्रा चेत्येवं नित्यास्तु षोडश। अच्छा। तो एवं नित्यास्तु षोडशा इति अस्य अयम् अर्थः। तो षोडश नित्या षोडशक नामोपन्यासः कृतः। अस्य ग्रन्थस्य नित्या षोडशार्णवः इति नाम कथं भवति? यतोहि नित्याः षोडश सन्ति। प्रथमा नित्या कामेश्वरी
और पंचदश तिथिना नित्याः महात्रिपुर सुंदरी नित्या व्यापिका, अर्थात पंचदश नित्यासु चंद्रकलासु महात्रिपुर सुंदरी नाम षोडशी नित्या व्याप्नोति। तस्यायं मुख्यत्वात् अन्यासामपि यद्वा तया अधिष्ठितत्वात् सर्वासां नित्या षोडशकत्वं नित्यात्वम्। उक्ता नित्यास्तुतिभिर्युक्तै नित्याभिः सदृशतरा न सन्ति लोके लक्ष्मीदा जगनञ्जराश्च मन्त्रा, तस्मात् ताः शुभमतयो भजन्तु नित्यं जपार्चाहुति समुपासना विशेषैः। प्रपञ्चसारे अग्रे प्रपञ्चसारः अस्माभिः अधीयते, तो अग्रे अस्य नित्यानां निरूपणं भविष्यति। तो लोके लक्ष्मी धनादि दातृत्वं जगदनुरञ्जना अर्थात जगद्व्यामोहकत्वं जगद्वश्यं नित्यासदृशाः अन्यत् किमपि नास्ति। नित्यासदृशं नित्याभिः सदृशतरः तस्मात् ताः तस्मात् शुभमतयः ताः नित्यं जप अर्चा आहुति उपासना इत्यादिभिः नित्यानाम् उपासनां कुर्युः। अन्यत्रापि एकमेव प्रकाशाख्यः परः कोऽपि महेश्वरः तस्य शक्तिर्विमर्शाख्या गीयते नित्या या गीयते बुधे विमर्शाख्या च सा नित्या पाञ्चविध्यं समागता। तो एक एव शक्तिः तत्र अस्य महद्विस्तरः शैवपरिभाषायां वर्तते। एका एव शक्तिः विमर्शाख्या शक्तिः, सा विमर्शाख्या शक्तिः भवति स्वातन्त्र्यशक्तिः। सा एव स्वातन्त्र्यशक्तिः पञ्चधा स्वात्मानं विभजति। तो नित्या पञ्चधा भेदमापन्ना शृणुदेवी महानित्या माधव त्रिपुरसुन्दरी यया विज्ञातया देवी जगत्क्षोभ प्रजायते। तो पदादि पंचदश्यन्तं तिथिक्रमेण स्थितः तिथि नायिकानाम् अभ्यर्चत तदनु महानित्या पूर्णाख्या समर्चनीया। अर्थात तिथि नायिकानाम् अग्रे वक्ष उपरि यद्भवता प्रोक्तं कामेश्वरी भगमालिनी नित्यक्लीना भैरुना वनिवासिनी इत्यादीनां नायिकानाम् अंगनित्यानाम् अर्चनां विधाय तदनन्तरम् अहः इति षोडश स्वरस्य वाचिका भवति महापूर्णा महानित्या। सा महानित्या भवति महात्रिपुरसुन्दरी। तस्याः शृणुदेवी महानित्याम् आदौ त्रिपुरसुन्दरी। अर्चना काले अंगदेवतानां पूजनं विधाय तदनन्तरं षोडशनित्यानां पूजनं विधाय तदनन्तरं महानित्याया पूजनं क्रियते। किन्तु आदौ महानित्याम् आदौ त्रिपुरादौ नाम तत्र किं भवति मूलनिषेचनन्यायेन आदौ महानित्या महात्रिपुरसुन्दर्याः वृत्तान्तं सर्वादौ उपन्यस्यते यया विज्ञातया देवी जगत्क्षोभ प्रजायते। अस्या महानित्यायाः विज्ञानमात्रेण ज्ञानेनैव किं भवति जगत्क्षोभ प्रजायते। समुदाय रूपस्य क्षोभः अर्थात जगतः षट्त्रिंशत् तत्त्वात्मकस्य जगतः क्षोभः भवति। क्षोभः सशक्षोन्मेष एव आगमेषु क्षोभ इति पदेन निर्दिश्यते। यः क्षोभः प्रजायते जगतः सृष्टि सर्वादौ ज्ञानेच्छा क्रिया इत्यादि क्रमेण जगतः या सृष्टिर्भवति तादृशी सृष्टिः इदानीमपि भवति। अर्थात हृदये ज्ञानेच्छा क्रियाणाम् ऐकलव्यं भवति। सशिक्षोन्मेष दशायां यादृशक्षोभः भवति। क्षोभः भवति हन्त इमे लोकान् लोकपालांश्च सृजा इति तत्सृष्ट्वा तदेवान् प्राविशत् सोकामयत् स ऐक्षत ईक्षणादि कामनादि इत्यादीनां कर्तृत्वम् एतेषाम् एव आगमेषु क्षोभ इति पदेन निर्देशः भवति। जगत्क्षोभपासां विज्ञातमात्रेण अस्य विज्ञानमात्रेण जगत्क्षोभ प्रजायते। यया विज्ञातया देवी जगत्क्षोभ प्रजायते महानित्यामेव महात्रिपुरसुन्दरी सर्वादौ व्याख्यायते। सा महात्रिपुरसुन्दरी कीदृशी आकाशानिल सप्तार्ची सलिलावनिभेदतः एक गुणवृद्ध्या च तिथि संख्यात्वमागता। आकाशस्य एक गुणा अनिलस्य द्वौ सप्तार्षि वह्नेः त्रीणि सलिलस्य चत्वारि और अवनेः
पंच गुणवती मही एवं पंच चतुः त्रि द्वि एक इति आहत्य तिथि संख्यात्वम् आगता। तत्र तिथि संख्यात्वम् अत्र विपरीतेन भवति। सलिलः पंचगुण सलिलस्य पृथ्वी प्रथमा तिथिम् आरभ्य पंचमी तिथि पर्यन्तं पृथ्वी तत्त्वं भवति। पृथ्वी तत्त्वस्य पंचगुणाः सन्ति और पंचमी षष्ठीम् आरभ्य दशमी एकादशी पर्यन्तम् अपाम् अप्सु चतुर्गुणमयः आपः तद्वत् एते एकैकस्य तिथेः एकैकस्य तिथि संख्यात्वम् आगताः। विमर्श रूपिणी नित्या षोडशी सा विमर्श रूपिणी भगवती सर्वान् व्याप्नोति तत्त्वान् व्याप्नोति तत्त्वानां गुणान् व्याप्नोति। गता सा षोडश भेदे त्रिपुरा परमेश्वरी षोडश भेदैः सा त्रिपुरा परमेश्वरी षोडश भेदमापन्ना। सुंदरी आदि महापूर्णम महापूर्वम महा आदौ महा तदनन्तरं सुंदरी और त्रिपुर इति सुंदरी आदि महापूर्वम विचित्रान्तं समन्तता। तत्र महापूर्व प्रथमा महात्रिपुर सुंदरी और सर्वान्ते विचित्रा यद्वा चित्रा। तत्र नामेक देश ग्रहणे नामदेश भीमसेन इति भीम एव भवति एवं विचित्रा इति येषां मते विचित्रा भवति तस्तेषां मते अपि चित्रा एव तत्र पूजनादि अवसरे चित्रा एव स्वीक्रियते। प्रतिपद प्रभृतादिव्यः पौर्णमास्यान्तिका क्रमात् एकैकां पूजयेद्यो हि स सौभाग्यं परं लभेत्। प्रतिदिनम् एकैकायाः नित्यायाः यदि पूजनं कुर्यात् चेत् तस्य महत् सौभाग्यं जायते। तो एकैकस्य तिथेः एकैका नित्या भवति तासां पूजनेन साधकस्य महत् सौभाग्यं भवति। अतएव इतः अग्रे श्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थावभासे। चलिए नारायण। आचार्य चरण कमलेभ्यो नमो नमः। नमो नारायण। स्वामी चरण। नारायण।